दूरात् आगतवती इति एकः विषयः। चेन्नैनगरतः मुम्बै पर्यन्तम् आगत्य मुम्बै नगरे एतादृशचित्राणि प्राप्तवती। सो वयं सर्वे मधुमक्षिकाः किल। भवतः गृहमपि इतस्तात् दूरमेव भवति किल। समीपं बहु निकटं पार्श्वे मन्दिरस्य पार्श्वे इति गृहाणि न सन्ति, किन्तु अस्माकं सर्वेषां चिन्तनम् एकमेव अस्ति, संस्कृतम् इति। एकं सम्यक् कृतम् इत्येव संस्कृतम् इति वदामः। यदा वयम् एतस्य कृते बहून् वचनानि वक्तुं शक्यते, पदं स्वीकृत्य संस्कृतम् इति पदं स्वीकृत्य। सो ईश्वरः संस्कृतं, भाषा संस्कृतं, जीवनं संस्कृतं, मानवजन्म संस्कृतं सम्यक् कृतं किल। अस्माकं सर्वेषां नासिका नेत्रं भिन्न भिन्नं स्यात्, किन्तु दृष्टिः, वासना, श्रवणं समानमस्ति। संस्कृतकुटुम्बे वयं सर्वे मिलितवन्तः इति बहु आनन्दकरविषयः। मधुमक्षिका इति उक्तवती। बहवः पृच्छन्ति बहु दूरात् आगच्छति किल इति। मधु रुचिं पश्यति चेत् यत्र यत्र आवश्यकं तत्र तत्र मक्षिका गच्छति। मधुमक्षिका सामान्यमक्षिका न गच्छति। अत्रैव आम्रफलमस्ति, तस्य उपरि उपविशामि, तत् स्वाद्यम् अहं स्वीकरोमि, अहं जीवामि यावत्पर्यन्तम् आम्रफलमस्ति तावत्। समीपे एव अन्यमपि भवति, तस्य उपरि अपि उपविशामि, तदपि खादामि। तस्य विवेचनं न भवति। क्षिकायाः विवेचनशक्तिः भवति, किन्तु मधुमक्षिकायाः विवेचनं विवेकं बहु अधिकं भवति। यत्र यत्र अस्ति तत्र गच्छति, तस्य स्वाद्यं स्वीकरोति, स्वयं पिबति, तद्मात्रं न चिन्तयति। बहु रुचिकरमस्ति, मम परम्परायाः निमित्तम् अन्यमक्षिकाणां निमित्तं ददामि, तद्मात्रं न, ते पिबन्तु, यद् शेषमस्ति जनानां कृते औषधरूपेण ददामि इति चिन्तनं भवति। एतदेव मम वैभवं किमपि नास्ति। पूर्णमपि संस्कृतं, संस्कृतभारती इति कारणेन एव अत्र आगतं। सामान्यतया विजि इति नाम भवति। मन्दिरस्य अन्तः अपि अनुमतिः भवति वा इति न जानामि। संस्कृतभारत्याः कारणेन एतादृशमित्राणि सर्वाणि प्राप्तवती। IIT स्पेलिङ्ग् कथं लेखनमित्यपि अहं न जानामि, किन्तु तावत् प्रवेशं प्राप्तवती इत्युक्ते पूर्णं संस्कृतभारत्याः एकमेव। अत्र मम प्रयाणविषये एव वक्तुमिच्छामि। अहं 2009 पूर्वं संस्कृत विजि चन्द्रन् इति नाम्ना मम नाम आसीत्। मम पतिः जयचन्द्रन् अस्ति। विजि चन्द्रन् इति नाम्ना मम जीवनं चलन् आसीत्। तदनन्तरं तत्र आगतवती, संस्कृतभारत्याम् आगतवती। सर्वे श्रुतवन्तः मम नाम प्रथमपदं किल। मम इति विषये एव प्रथमपदं भवति। तत्र मम नाम जयचन्द्रः इति आरम्भं कृतं। सर्वे जनाः पुल्लिङ्गं वा भवतु स्त्रीलिङ्गं भवतु सर्वे अपि योजयित्वा वदन्तः आरम्भम्, एतत् आवश्यकं, चन्द्रन् पृथक् स्थापयामि गृहे एव इति। विजि इति आगतं तदा विजि संस्कृतम् इति मम तस्य यात्रा जातमस्ति। 10 दिनशिबिरं सर्वे आगताः। संस्कृतभारत्याः 10 दिनशिबिरं परिचयः अस्ति वा? 10 दिनं नास्ति चेत् सम्भाषणमेव। मम नाम इति तथा वाक्यनिर्माणं, पठनं, लेखनं सर्वं प्ले स्कूल् वत् पाठयन्ति। तदा श्रवणमाध्यमेन वयं पठामः। नित्यजीवने संस्कृतम् अस्ति वा? सम्भाषणम् अस्ति वा? यूनिवर्सिटि मध्ये सम्भाषणम् अस्ति, मन्दिरेषु सम्भाषणम् अस्ति, रामायण नारायणीयम् एतादृशग्रन्थेषु, महाभारतग्रन्थेषु संस्कृतम् अस्ति। यदा वयं पृच्छामः संस्कृतं भाषा इति वदामः, मन्दिरश्रवणं, यागसमये, पूजासमये एव श्रवणम् इति मात्रं न, व्यवहारिकजीवने अस्ति। मलयाळं वा भवतु, तेलुगु वा भवतु, तमिळ् वा भवतु, भारतीयः भवति चेत् संस्कृतस्य स्पर्शनं विना ऐ डोण्ट् नो संस्कृत इति वदति अबद्धमेव। कारणं LOOK इति पदं किं पदं भवति? LOOK इंग्लिश् पदमस्ति। अर्थं किम्? दृश्यमेव किल। तदेव लोकः। लोक् इति पदं हिन्दी भाषायाम् अस्ति, मराठी भाषायाम् अस्ति, संस्कृते अस्ति, हिन्दी भाषायाम् अस्ति, सर्वभाषासु न आङ्ग्लभाषायामपि अस्ति। संस्कृतस्य दर्शनं कथम् इत्युक्ते, समुद्रं गच्छन्ति, जुहु बीच् वा चपाटी बीच् वा गच्छन्ति, जलस्य रुचिः लवणं किल। लवणं द्रष्टुं शक्नुवन्ति वा?
न द्रष्टुं शक्नोति। लवणं पृथक् करोति चेदेव। एवमेव संस्कृतं सर्वभाषासु संस्कृतस्य निमज्जनमस्ति। संस्कृतमपि सर्वभाषासु अस्ति, सर्वभाषासु संस्कृतम् इति वदन्ति। लिङ्ग्विस्टिक् लाङ्ग्वेज्, लिङ्किङ्ग् लाङ्ग्वेज् इति वदन्ति। सर्वभाषासु वयं लिङ्क् कर्तुं शक्नुमः। यदा कदापि एकपदं स्वीकृत्य अन्यभाषासु लिङ्क् कर्तुं शक्नुमः। अनन्तरं वैज्ञानिकी भाषा, सैन्टिफिक् लाङ्ग्वेज्। कथं तस्य अक्षरक्रमः। इदानीं अहं तमिळ्नाडुतः आगतवती। तमिळ्नाडु मध्ये पश्यामः अक्षराणि अ इ उ स्वराक्षराणि सामान्यं प्रमाणं। व्यञ्जनाक्षरं गच्छामः ताङ चाङ टाण तान पाम एव भवति। मध्ये अक्षरत्रयं नास्ति। गङ्गा निमित्तं का एव पदम् उपयोगं कुर्मः। गङ्गा का एव अक्षरं गङ्गा एव लिखति चेदेव अत्र पूर्णभाषा नास्ति। इदानीं हिन्दी स्वीकुर्मः। अत्र राम इति लिखामः। किं वदामः वयं? राम लडकः इति लिखामः। किं वदामः? राम। मम नाम इति पदं तत्र लिखामः। किं वदामः? हिन्दी मध्ये चिन्तयति चेत् मम नाम इत्येव। अत्र यद् लिखामः तद् पठामः, सम्बन्धः बहु न्यूनं भवति। किन्तु संस्कृतम् इति स्वीकुर्मः, यत् अक्षरमस्ति अक्षरसम्बन्धितमेव उच्चारणं भवति। प्रत्येकपदस्य अपि एकः अर्थः अपि भवति। यदपि एकं पदमस्ति तस्य सम्बन्धः भाषया सह भवति। यदा सम्बन्धः अस्ति इति कारणेन वैज्ञानिकी भाषा, स्पीच् थेरपि निमित्तं बहु उत्तम भाषा अस्ति। एतत् सर्वम् अनन्तरं भाषा, अन्यभाषायाः कौशलं। हिन्दी मध्ये सम्भाषणं कर्तुम् इच्छति जनाः, पठितुं सम्यक् जानन्ति, सम्भाषणं न जानन्ति। सो तत्र संस्कृतम् आगच्छति। हिंदी भाषायाम् अपि सम्भाषणं कर्तुं, हिंदी में संभाषण, सरल संभाषण करने के लिए संस्कृत प्रयोजनकारी। సో తెలుగులో చక్కగా మాట్లాడాలి అనుకున్నప్పుడు తెలుగు సంబంధం పదాలన్నీ కూడా సంస్కృతంలో ఉన్నాయి. సో సర్వ భాషాసు अपि यत् लिङ्किङ्ग् अस्ति इति कारणेन एतत् सर्वम् इंग्लिश् भाषा वक्तुम् इच्छति। मम चरित्रं वदामि। यदा 2009 मध्ये अत्र आगतवती, संस्कृतभारतीं प्रविष्टवती, तमिळ् भाषां वदामि तावदेव, तेलुगु सम्भाषणं जानामि तावत् पर्यन्तमेव। आङ्ग्लभाषायाः स्पष्टनमेव न बीकम् कृतवती एजुफोन् मध्ये। I couldn't speak any single word also in correct pronunciation. So after I reach this, I can give, they can learn, they can understand the language or not, I don't care, but I can give more than 1 hour speech in English. So it gave me that much of confidence. So सामान्यतया वदामः Google एतत् सत्यं वा? अहं न जानामि। Google सत्यं वा? मम विषये जानाति वा? मम विषये अहं जानामि। अतः भाषा अध्ययनार्थम् एतत् प्रयोजनकारी अस्ति इति 2009 मध्ये 10 days क्लास् अटेण्ड् कृतवती। प्रशिक्षणमिति संस्कृतभारत्याः विशेषकार्यक्रमः भवति। तत्र 10 दिनानि, इदानीं 12 दिनानि कृतवन्तः। 10 दिनानि पूर्णं संस्कृतभाषया एव। भोजनं संस्कृतभाषा, क्रीडा संस्कृतभाषा। बहवः जनाः वदन्ति रात्रौ निद्रां कृत्वा उत्थाय तमिळ् भाषायाः स्वप्नमेव नास्ति, सर्वम् आगच्छतु, उपविशतु इत्येव संस्कृतमेव शृणुमः। अतः 10 दिनानि पूर्णतया संस्कृतवातावरणे आवश्यकं रेसिडेन्शियल् मध्ये कृतवती। तदनन्तरम् इदानीं सुमन्त् महोदय तदृशः जानन्ति, मां ब्रेक् कर्तुमेव कष्टम् अनुभवन्ति। स्टार्टिङ्ग् ट्रबल् आसीत्, सम्भाषणं यदा मुखे आगतम् आसीत् तदा इदानीं निरलगति आगच्छति, निजभगिनी स्थगयतु इति वक्तुं प्रयत्नं कुर्वन्तः। तावत् सरलतया प्रवाहतया सम्भाषणम् आगच्छति। पठनं सुलभं। यदा स्क्रिप्ट् लिखामः, आरम्भे अस्माकं कृते भीतिः, अक्षराणि तमिळ्नाडु मध्ये न सन्ति। अत्र पूर्णतया व्यतिरेकजनाः एव हिन्दी भाषां न पठतु इति उद्यमं मम षष्टिवयः तावत्पर्यन्तं यदा बाल्यकालात् शृणोति अस्मि। हिन्दी मास्तु, संस्कृतं, हिन्दी मास्तु चेत् संस्कृतं निश्चयेन मास्तु इति उक्त्वा मास्तु इति स्थले आगत्य अस्तु, आवश्यकम् अस्तु इति वयं परिवर्त्य इदानीं बहवः जनाः तमिळ्नाडु मध्ये कार्ये संयोजनं कृतवन्तः। अस्माकम् आटो चालकः अपि प्रयाणं कुर्मः संस्कृतभाषया एव। सः कति रूप्यकाणि आवश्यकं, 50 ददातु, स्वीकरोतु इति वदामः। यदा जलम् आनयति अत्र स्थापयतु, मुखम् एकवारं पश्यतु, अत्र स्थापयतु, अस्तु इति वदति।
तादृशम् अभ्यासः जातः। एतत् कारणं संस्कृतभारत्याः मम एतद् ज्ञातमिति शैली सरला शैली अस्ति। अत्र भवन्तः सर्वे सम्भाषणं के जानन्ति? अहं सरलसम्भाषणं जानामि। भवन्तः न जानन्ति किल? अन्ये सर्वे न जानन्ति। भवती जानाति? हस्तम् उपरि करोतु। 1 2 3 4 अर्थं चेत् अर्थमेव जानामि इत्यर्थः। 5 जनाः न 5 जनाः सम्भाषणं जानन्ति, अन्ये जनाः न जानन्ति। स्पष्टम्? आं वा? अस्तु। अतः मम कार्यं सुलभम्। अहं किमपि वदामि भवन्तः अर्थमेव न अवगच्छन्ति। ओ पण्डिता अस्ति इति वक्तुं शक्नोमि। हस्तं जानामि। सम्भाषणम् आगच्छति चेत् एव हस्तम् अर्थं जानाति वा न वा मम चिन्ता नास्ति। अस्तु, दीपः वदामः। दीपः, गोलदीपः। सर्वे ये न जानन्ति भवन्तः सर्वे प्लेस् पृच्छन्तु। अन्ये जनाः भवन्तः पश्यन्तु, किमपि न वदन्ति। अस्तु, 5 जनाः हस्तम् उन्नीतं कृतवन्तः। एते न जानन्ति इति कारणेन एतेषां कृते मार्क्स् स्टार्स् मात्रं स्थापयन्ति। अस्तु, दीपः। प्ले स्कूल् स्टूडेण्ट्स् कथं वदन्ति? अभिनयं करोति चेदेव, नो चेत् UKG प्रमोशन् भवति। दीपः, तैलदीपः, दण्डदीपः, गोलदीपः, अलङ्कारदीपः। मलयाळं भाषायाम् अस्ति वा नास्ति वा? दीपः अस्ति वा नास्ति वा? दीपः इति पदमेव अलङ्कारदीपः अस्ति किल? न जानामि इति कथं वदन्ति? अस्तु, मन्दिरम् अस्ति। मन्दिरे किम् अस्ति? मूर्ति अत्र भवति वा? गोपुरम् अस्ति, शिखरम् अस्ति, घण्टा अस्ति। वदन्ति अहं संस्कृतं न जानामि इति वदन्ति। अस्तु, मन्दिरे किं किम् अस्ति? एकैकः वदामः। देवः अस्ति, मन्दिरे देवता अस्ति, देवी अस्ति। पूर्णवाक्यं वदामः। मन्दिरे अर्चकः अस्ति, मन्दिरे पुष्पम् अस्ति, मन्दिरे प्रसादम् अस्ति, मन्दिरे जलम् अस्ति, मन्दिरे पण्डितः अस्ति, मन्दिरे ध्वजम् अस्ति। सर्वे वदामः। पश्यतु, मम मित्रमस्ति। मन्दिरे प्रसादम् अस्ति। प्रसादम् इति पदं संस्कृतपदं सर्वे अङ्गीकुर्वन्ति। तस्य समानपदम् अन्यभाषया वक्तुं शक्नुवन्ति। प्रसादम् इति पदमस्ति, तस्य इदानीं पापः इति सिन् इति वदामः। पुण्यम् इति पदस्य समानार्थम् अन्यभाषासु अस्ति वा? सिन् इति पदस्य पापम् इति अस्ति, पुण्यम् इति पदस्य समानं तद् भवितव्यं। वाटर् न जलम् इति वक्तुं शक्नुमः। तादृशार्थं तादृशपदानि अन्यभाषासु न सन्ति। प्रसादं, तीर्थं किल, पुण्यम्, एतादृशपदानाम् अन्यभाषासु अर्थमेव नास्ति। होली वाटर् इति वदति, तत्र अल्लल्लिमदेव होली वाटर्, अस्माकं कृते पवित्रजलम् इति वयं वदामः। अस्तु, मन्दिरे अर्चकः अस्ति, मन्दिरे पण्डितः अस्ति। किं किम् अस्ति? दीपः अस्ति। किं किं दीपः अस्ति तत्र? मन्दिरे तैलदीपः, पञ्चदीपः अस्ति, तैलदीपः अस्ति, कर्पूरदीपः अस्ति। उत्तमम्, कर्पूर आरती अस्ति, अखण्डदीपः अस्ति, पूजा साहित्यं, दीपः पूजा साहित्यं, पूजां करोति, अन्ये किं करोति? पूजां करोति, दर्शनं करोति, प्रार्थनां करोति, अर्चनां करोति, ध्यानं करोति, भजनं करोति। उत्तमं, भजनं करोति, पारायणं करोति। अन्य किं किं कुर्मः? यज्ञं करोति, आरतिं करोति, होमं करोति,
गायन्ति अन्ये किं कुर्वन्ति मुख्यविषयं न उक्तवन्तः न मन्दिरे किं कुर्मः नमस्कारं करोति एतत् किं परिक्रमा करोति प्रदक्षिणस्य अन्यभाषया परिक्रमा प्रदर्शनं समानार्थः अन्यभाषया अस्ति वा तस्य सो विशेषपदानि सर्वाणि तस्य अस्ति मन्दिरे तत् अस्ति गृहे किं किम् अस्ति गृहे अन्नम् अस्ति पाकशाला अस्ति पाचकशाला अस्ति पाकशाला गृहे किं किम् अस्ति गृहे अन्नम् अस्ति पूजा कक्षा अस्ति पुत्रः पुत्री अस्ति उत्तमं गृहे किं किम् अस्ति गृहे कपाटिका अस्ति किं किं कपाटिका अस्ति कपाटिका अस्ति शीतकपाटिका अस्ति वस्त्रकपाटिका अस्ति धनकपाटिका अस्ति उत्तमम् धनकपाटिका अस्ति पुस्तककपाटिका अस्ति अन्य आभरणकपाटिका अस्ति उत्तमम् अन्य पात्रकपाटिका अस्ति किल यथा कपाटिका इति एकं पदमेव नूतनं तदपि वयम् एकं किञ्चित् प्रयत्नं कुर्मः चेत् तत्र मम गृहे कपाटिका अस्ति मम गृहे धनकपाटिका अस्ति मम गृहे धनकपाटिका अत्र अस्ति मम गृहे पुस्तककपाटिका तत्र अस्ति चिन्तयितुं शक्नुमः कष्टं कुत्र आसन्दः अस्ति व्यजनमस्ति मम गृहे इति वदतु मम गृहे आसन्दः अस्ति मम गृहे व्यजनमस्ति मम गृहे दूरदर्शनम् ಅದು दूरदर्शन नाम समीपदर्शनम् अन्य मम गृहे उत्पीठिका अस्ति मम सर्वे वदामः इतः परं रिलीस् अभवत् मम गृहे गोलदीपः अस्ति मम गृहे दण्डदीपः अस्ति मम गृहे मातामही अस्ति मातामही अस्ति पूर्णवाक्यं मम गृहे पितामही आधार कार्ड निमित्तं नास्ति स्वयं पदानि वदामि अस्ति मम गृहे पुत्रः अस्ति मम गृहे पुत्री अस्ति उत्तमं मम गृहे भ्राता अस्ति मम गृहे सहोदरः अस्ति सर्वे वदामः येन मौनम् उपविशन्ति FA1 एग्जाम करोति मौनजनाः सर्वे जानन्ति मम गृहे शयनकक्षा अस्ति शयनकक्षा अस्ति पतिः मम गृहे स्नानगृहम् अस्ति उत्तमं स्नुषा अत्र दातलीला पदं न आगच्छति मम गृहे दातलीला अस्ति संस्कृतपण्डितः उत्तमं स्नुषा अन्य मम गृहे वातायनम् इति पदं नास्ति मम गृहे विण्डो अस्ति मम गृहे विण्डो अस्ति मम गृहे AC अस्ति वातानुकूली अस्ति यदा पदं किञ्चित् योजयामः तस्य निमित्तं डिक्षनरी न आवश्यकम् अन्य महोदयः वदति वातानुकूली ओ मम गृहे वातानुकूली अस्ति इति वयम् अनन्तरं योजयितुं शक्नुमः तस्य निमित्तं पदस्य अन्वेषणं न कुर्मः लघुबालकः करोति वा प्ले स्कूल् मध्ये आगत्य एतत् किम् इति न पृच्छति मिस् वदति अत्र आगत्य अस्माकं कृते मेसेज् मम गृहे दौहित्रः अस्ति अन्य मम गृहे आटो यानम् अस्ति मम गृहे कार्यानम् अस्ति मम गृहे द्विचक्रिका अस्ति अत्र उत्तमं मम पतिः अत्र अस्ति भगिन्या गृहे मार्जारः अस्ति इति एवं लघु लघु पदानि वयं जानीमः मम गृहे अस्ति इति इदानीं स्पून् न जानामि चिन्ता नास्ति कोऽपि आगत्य आडिटिङ्ग् करोति वा एतत् स्पून् उक्तवती वा चमसः किन्तु संस्कृतं वदति मम गृहे स्पून् अस्ति संस्कृतगृहम् अभवत्
किल अतः प्रयत्नः अत्र आवश्यकः मुखे प्रयत्नः आवश्यकः अतः आरम्भस्तरः प्रौढजनानां सम्भाषणं वयं न अर्थम् अवगच्छामः एव किन्तु मनसि यत् किञ्चित् बन्धनमस्ति तद् उद्घाटयामः चेत् स्वतया आगच्छति श्वासनिश्वासे संस्कृतं भवति अतः तन्निमित्तम् इदानीं किं पदस्य स्पष्टमस्ति स्पष्टमस्ति अहं गीतं गापयामि गायन् उदयति सूर्यः सर्वदा चिन्तनीयम् अभिनयं करोति चेदेव परीक्षा नास्ति नो चेत् निश्चयेन परीक्षां स्थापयित्वा एव बहिः नो चेत् स्टाण्ड् अप् आन् द उत्पीठिका प्रसन्नमहोदय अङ्गीकृतवान् उदयति सूर्यः आकाशे विकसति पुष्पम् उद्याने गायति पक्षी वृक्षाग्रे सुप्रभातं ब्रूमहे अस्तु ओंकारपदं परीक्षा इति उदयति सूर्यः आकाशे विकसति पुष्पम् उद्याने गायति पक्षी वृक्षाग्रे सुप्रभातं ब्रूमहे प्रथमपङ्क्तिम् अवगतवन्तः प्रथमपङ्क्ति का स्पष्टमस्ति पुनः एकवारम् अर्थं जानाति स्वभाषया आकाशे सूर्यः उदयते आकाशे सूर्यः अस्ति आकाशे किं किम् अस्ति आकाशे सूर्यः अस्ति आकाशे नक्षत्रः आकाशे चन्द्रः अस्ति आकाशे मेघः अस्ति आकाशे तारा अस्ति अन्य आकाशे पक्षी अस्ति आकाशे किं किम् अस्ति आकाशे गृहमस्ति सूर्यः अस्ति तारा अस्ति मेघः अस्ति पक्षी अस्ति अत्र कुत्र सूर्यः अस्ति चन्द्रः कुत्र अस्ति मेघः कुत्र अस्ति आकाशे मेघः अस्ति अभवत् अत्र अकारान्त पुल्लिङ्गशब्दस्य पूर्णरचना जातं किल आकाशः आकाशे आकाशः आकाशे मार्गः मार्गे किं किम् अस्ति मार्गे किं किं गच्छति आटोयानं गच्छति पशु गच्छति मार्गे आटोयानम् अस्ति मार्गे द्विचक्रिका अस्ति द्विचक्रिका अस्ति मार्गे लोकयानम् अस्ति पशु अस्ति मार्गे कार्यानम् अस्ति मार्गे जनः अस्ति मार्गे उत्तमं मार्गे वृक्षः अस्ति मार्गे आपणः अस्ति मार्गे प्रवासी अस्ति मार्गे प्रयाणी अस्ति मार्गे पाठशाला अस्ति रुग्णालयः कुत्र अस्ति मार्गे अस्ति कार्यानं कुत्र अस्ति मार्गे अस्ति आकाशः आकाशे मार्गः मार्गे दीपः अस्ति मार्गः मार्गे वृक्षः वृक्षे किं किम् अस्ति वृक्षे फलमस्ति पुष्पं कुत्र अस्ति पुष्पं वृक्षे अस्ति पुष्पं कुत्र कुत्र अस्ति पुष्पं वृक्षे अस्ति उद्याने अस्ति गृहे अस्ति तटाके अस्ति उत्तमम् आपणे अस्ति सरोवर अस्ति मन्दिरे अस्ति सरोवर माला अत्र एतदेव माला नावश्यकं पात्रे अस्ति सरोवर अस्ति सरोवरे अस्ति इति
लघु लघु पदानि वयं स्वीकुर्मः। इदानीं पुष्पं मालायाम् अस्ति, मालायाम् अस्ति, पुष्पं मालायाम् अस्ति। दूरवाणी उत्पीठिकायाम् अस्ति। अन्य सामान्य व्यवहारिक भाषायां तादृशभेदः अस्ति वा? किं वदति अत्र मलयाळं मध्ये? दूरवाणी उत्पीठिकायाम् अस्ति, एकवाक्यं वदतु। मलयाळ भाषायां वदतु। पुरतः अस्ति, अस्ति। अतः अत्र वयम् उत्पीठिकायां पूर्णपदं वदति, अग्रिम अक्षरं योजना भवति। तावदेव संस्कृतस्य उत्पीठिका वाटिका इति न भवति। उत्पीठिकायाम् अस्ति इति एकं पदम्। उत्पीठिकायां किं किम् अस्ति? स्यूतः अस्ति, उत्पीठिकायां स्यूतः अस्ति। स्थालिका फलम् अस्ति, वाक्यम्। स्थालिका फलम् अस्ति, स्थालिका पुष्पमाला अस्ति, पुष्पमाला पुष्पम् अस्ति, पुष्पमालायां पुष्पम् अस्ति। उत्पीठिका भूमि अस्ति, उत्पीठिका भूमि अस्ति, भूम्याम् अस्ति, उत्पीठिका भूम्याम् अस्ति। स्थालिका उत्पीठिका अस्ति, उत्पीठिका पाकशाला अस्ति, पाकशालायाम् अस्ति, पाकशालायाम् इति दीर्घं कृत्वा वदामः, यां शीघ्रम् आगच्छति। अतः उच्चारणमेव अत्र प्राधान्यता अस्ति। तस्मिन् विषये किञ्चित् चिन्तयामः चेत् मुखतः यथेष्टं वार्ताः आगच्छन्ति। कथा पुस्तकम् अस्ति, कथा पुस्तकम् अस्ति, पुस्तकम् अस्ति, पुस्तके अस्ति। मन्दिरम् अस्ति, मन्दिरे अस्ति। गृहम् अस्ति, गृहे अस्ति। नीतिः कथा अस्ति, नीतिः नीति किं वदति? नीति मोरल्, नीतिः कथा अस्ति, कथायाम् अस्ति। कथा पुस्तकम् अस्ति, पुस्तकालयम् अस्ति, पुस्तके अस्ति। पुस्तकं कपाटिका अस्ति, पुस्तकं कपाटिकायाम् अस्ति। कपाटिका गृहम् अस्ति, कपाटिका गृहे अस्ति। गृहं मार्गः अस्ति, मार्गः अयोध्या अस्ति, अयोध्या अस्ति, मार्गः अयोध्या अस्ति। मुम्बै नगरे नास्ति, अयोध्या अस्ति। उत्तमं, मार्गः अयोध्यायाम् अस्ति। अयोध्या उत्तरभारतम् अस्ति, उत्तरभारतं भारतदेशः अस्ति, भारतदेशे देशे अस्ति। भारतदेशः एशिया खण्डः अस्ति, एशिया खण्डः भूलोकमस्ति, भूलोकः सौरकुटुम्बमस्ति। सौरकुटुम्बम् इन् इंग्लिश् सौर, सूर्यस्य कुटुम्बं। सौरकुटुम्बं प्रपञ्चमस्ति, प्रपञ्चम् ईश्वरः अस्ति, प्रपञ्चम् ईश्वरे अस्ति। ईश्वरः हृदयमस्ति, हृदयं शरीरमस्ति, शरीरं प्रकोष्ठः अस्ति, शरीरं प्रकोष्ठे अस्ति, प्रकोष्ठः मन्दिरम् अस्ति, प्रकोष्ठं मन्दिरे अस्ति, प्रकोष्ठः मन्दिरमस्ति वा? प्रकोष्ठः मन्दिरे अस्ति। सो एतदेव एकं किमपि चिन्तयित्वा गृहे वस्तूनि भवति किल, व्यजनं गृहे अस्ति, गृहं मार्गे अस्ति, मार्गः वीथ्याम् अस्ति, वीथिः प्रदेशे अस्ति, प्रदेशः एवं
यदा एतस्य अभ्यासः यदा कुर्मः रात्रिसमये निद्रापूर्वं सो इदानीं भवन्तः कृते यदा या रात्रि भवति इति अहं न जानामि इत्युक्ते कार्यं तादृश नगरकार्यम् इति कारणेन मुम्बैनगरस्य कार्यं यदा समयः इति यदापि निद्रापूर्वम् अस्मात् दूरं स्थापनीयं दूरवाणी दूरं स्थापयित्वा एकक्षणं निमीलयामः 100 अधिक कोटिसहस्रचिन्तनानि अत्र आगच्छन्ति तस्मिन् समये संस्कृतेन चिन्तनीयं तस्मिन् समये संस्कृतेन चिन्तनीयं विषयद्वयं रहस्यद्वयं कारणं यदा संस्कृते वयं ट्रान्स्लेशन् अत्र कुर्मः तत्र किं पदम् आगच्छति इति चिन्तनं गच्छति प्रातःकालतः रात्रिपर्यन्तं कष्टेन वा सुखेन वा दुःखेन वा श्रद्धया वा कार्यं कृतवन्तः तादृशचिन्तनानि किमपि न आगच्छति स्वभाषया चिन्तयितुं शक्यते बहूनि विषयानि एषः एवम् उक्तवती एषः एवं कृतवान् पुत्रः न पठितवान् पतिः पीडयत् अस्ति श्वशुरः एवं सर्वविधविषयाः अत्र आगच्छन्ति चिन्तयतु संस्कृतेन चिन्तयतु समानचिन्तनानि संस्कृते इति चिन्तनं कुर्मः तत्र दुःखात् दूरम् आगच्छामः अस्माकम् आनन्दस्य समीपं गच्छामः तदेव रहस्यमस्ति अनन्तरं पूजां कुर्मः नूनादिनं दीपज्वालनं कुर्मः वा न कुर्मः नूनादिनं एवं वा कुर्मः तस्मिन् समये चिन्तनं संस्कृतेन अहं पुष्पं समर्पयामि तत्सर्वं स्वभावे पूजा कुर्वन्तः सन्ति पुष्पं स्थापयामि कुङ्कुमं स्थापयामि चन्दनं धरामि वस्त्रं धरामि वस्त्रं समर्पयामि मालां अलङ्कारं करोमि मालया अलङ्कारम् एवं मालया इत्यहं न जानामि तृतीया विभक्ति वा चतुर्थी विभक्ति वा न जानामि चिन्ता नास्ति माला अलङ्कारं करोमि अहं करोमि अलङ्कारं करोमि संस्कृतं भवति मध्यपदं श्रोतया तस्य शुद्धतां प्राप्य पुनः तत्र मालया अलङ्कारं करोमि इदानीं किं कुत्र इति पदद्वयस्य स्पष्टता अस्ति वा एकवारं वदामः किं कुत्र किं कुत्र व्यजनम् अस्ति व्यजनम् अस्ति अभिनयं व्यजनम् अस्ति व्यजनम् अस्ति व्यजनम् अस्ति व्यजनं व्यजनानि व्यजनं व्यजनानि व्यजनं वातायनं पुष्पं कमलं तिलकं गोपुरं व्यजनानि सन्ति व्यजनम् अस्ति व्यजनम् अस्ति व्यजनम् अस्ति व्यजनानि सन्ति नक्षत्रम् अस्ति नक्षत्राणि सन्ति वातायनम् अस्ति वस्त्रम् अस्ति आभरणम् अस्ति आभरणानि सन्ति मित्रम् अस्ति यदा मित्राणि व्यजनानि इति वयं गणनां कुर्मः तत्र कति व्यजनानि सन्ति अहं वदामि मम गृहे व्यजनानि सन्ति भगिनी पृच्छति भवत्याः गृहे कति व्यजनानि सन्ति एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश व्यजनानि सन्ति कति व्यजनानि सन्ति कति वातायनानि सन्ति पञ्चवातायनानि सन्ति कति द्वाराणि सन्ति 10 द्वाराणि सन्ति इति कारणेन अधिकं वदामः अत्र आधार कार्ड रिकार्डिंग किमपि नास्ति रेशन कार्ड अधिकं वदामः तत्र यदा संख्या 10 वा 12 वा 15 वा वयं वक्तुं शक्नुमः अधिकम् अस्ति सन्ति अत्र छात्राः सन्ति संस्कृतछात्राः कति छात्राः सन्ति गणनं करणीयं वयं ग्रेड् स्कूल् एकं द्वे त्रीणि हस्तं दर्शयित्वा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त त्रयोदश
पंचदश छात्राः सन्ति कति छात्राः सन्ति 15 छात्राः सन्ति प्रकोष्ठे कति पुरुषाः सन्ति 3 4 कति पुरुषाः सन्ति 6 पुरुषाः सन्ति अत्र कति महिलाः सन्ति 15 महिलाः सन्ति 4 5 6 7 8 9 10 11 12 महिलाः सन्ति कति आसन्दाः सन्ति अत्र एकं 2 7 आसन्दाः सन्ति सप्ताहः अस्ति किल रविवासरः सोमवासरः कति दिनानि सन्ति सप्ताहे 7 दिनानि सन्ति सप्ताहे 7 दिनानि सन्ति मासे मासः अस्ति जनवरी मासः कति दिनानि सन्ति 31 दिनानि सन्ति 31 पदं न जानामि चिन्ता नास्ति 31 दिनानि सन्ति 31 अहं जानामि किल तत्र पुनः डिक्षनरी आवश्यकम् इति न चिन्तयामः अहं 31 दिनानि सन्ति इति वदति विजि भगिनी संस्कृतं न जानाति चिन्ता नास्ति मम तु दिनानि सन्ति इति मम मुखतः आगच्छति अग्रे 31 इति महोदय वदति अहं शृणोमि करोमि तत्र वयम् अन्वेषणं न कुर्मः डिक्षनरी अन्वेषणं न कुर्मः तावत् कति ग्रहाः सन्ति 9 ग्रहाः सन्ति कति पुराणानि सन्ति 18 पुराणानि सन्ति कति मासे कति मासाः सन्ति संवत्सरे 12 कति लिङ्गानि सन्ति भारते 12 लिङ्गानि सन्ति कति लक्ष्म्यः सन्ति कति इति पदस्य अर्थः किल अर्थं कति इत्युक्ते कौण्ट् इति न स्थापने कति इत्युक्ते गणना कति इत्युक्ते यदा मम बाल्यकाले अहं 62 इयर्स् मम अपेक्षया भगिन्याः द्वयमस्ति वयम् एवमेव पठामः एवम् 1 2 3 4 5 6 एवम् अङ्गुलीनां प्रयोगं कृत्वा एव वयं पठामः इदानीमेव सर्वम् एवमेव स्वैप् कृत्वा पठन्ति अत्र एतस्य प्रयोजनं बहु भवति प्रातःकाले उत्थाय अहम् एतत् कार्यं पाकशाला कार्यं समापयामि वस्त्रनिर्माणं सर्वं वस्त्रकपाटिकां सिद्धं करोमि इति एतद् स्पश्यामि चेत् मम स्मरणम् आगच्छति ओ मम कार्यम् एतद् अस्ति इति कार्यम् अत्र गणना कति इति पदस्य गणना किं कुत्र कति किं कुत्र स्पष्टमस्ति तत्र इदानीं प्रश्नं पृच्छामि वा न पृच्छामि अस्तु किं कुत्र कति कदा कदा समय सायंकालः सायंकालः मध्याह्नः रात्रिसमयः रात्रिसमये सायंकालः सायंकाले वादनं समय 1 वादनं 2 वादनं 3 वादनम् अत्र गट्यां दर्शयति 6 वादनं 6 वादनं एकवारं वदामः 1 वादनं 2 वादनं 3 वादनं 4 वादनं 5 वादनं 6 वादनं 7 वादनं 8 वादनं 9 वादनं 10 वादनं 11 वादनं 12 वादने चायं पिबामि अहं पिबामि अहं 6 वादने सायंकाले 6 वादने चायं पिबामि प्रातःकाले 6 वादने काफीं पिबामि रात्रि 9 वादने रात्रिसमये 9 वादने क्षीरं पिबामि वादने कालः एव सूच्यते जून् मासः जून् मासे समये सूचकमस्ति कदा प्रातःकाले मध्याह्ने रात्रिसमये सायंकाले रविवासरे अत्र वयम् एकं लघुगीतं गापयामः तत्रस्य जनानां मुखे एतद् पदं वयं हिन्दीजनाः मलयाळजनाः रविवासरः सोमवासरः स्वतः जानीमः
किन्तु तेषां कृते तस्य न भवति इति कारणेन गीतं भवति। रविवासरे रवा इड्ली सम्यक् जानन्ति। रविवासरे रवा इड्ली, सोमवासरे सोन पापड़, मंगलवासरे मसाला डोसा, बुधवासरे बज्जी बोंडा, गुरुवासरे गुरुवंदनम, शुक्रवासरे लक्ष्मी पूजा, शनिवासरे नवग्रह प्रदक्षिणा, रविवासरे स्पष्टं रवा इड्ली अस्ति। तेषां चिन्तनं रवा इड्ली मध्ये स्थापयामः, अज्ञात्वा रविवासरे इति वदन्ति। अत्र पठतु पठतु वदतु वदतु इत्येव न भवति। रवा इड्ली इत्युक्ते अत्र कनेक्ट् भवति। रविवासरे सोन पापड़ी, मसाला डोसा, बज्जी बोंडा, नवग्रह प्रदक्षिणा। वयं वासरः वासरे कदा रवा इड्ली भवति? रविवासरे। कदा गुरुवन्दनं करोति? गुरुवासरे। गुरुवासरे करोति, सर्वदा न करोति। गुरुवासरे गुरुवन्दनं करोति। लक्ष्मी पूजां कदा करोति? शुक्रवासरे करोति। कदा इति पदस्य स्पष्टता अस्ति? समयं कालसूचकः एव। अत्र किमपि यदा वयं पूजां कुर्मः सङ्कल्पं मध्ये आगच्छति। मेरोः दक्षिणे पार्श्वे तिथ्यां पौर्णमी तिथ्यां नक्षत्रयुक्तायाम् इति तत् सर्वत्र आगच्छति। वयं यदा सङ्कल्पं शृणुमः अर्चनासमये तत्सर्वं तत्र भवति पूर्णम्। इदानीं भवन्तः विभक्ति अपि जानन्ति इति कारणेन भक्त्या वदामि। तत्र सप्तमीविभक्त्याः प्रयोगः अधिकं भवति। यदा मन्दिरे अर्चनार्थं गच्छामः दक्षिणे मेरोः, तत्र अस्माकं भरतखण्डे भरतवर्षे मेरोः दक्षिणे पार्श्वे इति वयं वदामः। दक्षिणतमिळ्नाडुमध्ये जनाः, तमिळ्नाडुजनाः दक्षिणे पार्श्वे, एवं तस्य सङ्कल्पमपि पुनः एकवारं शृणुमः। अर्चकः वदति तदा वयमपि शृणुमः चेत् तत्र विभक्तीनां प्रयोगः एव अस्ति। यथेष्टविभक्तीनां किं कुत्र कदा अभवत्। इदानीं बालकः पठति, बालकः पठति, बालकः किं करोति? बालकः पठति, बालकः पठति, बालकः पाठं पठति, बालकः पाठं पठति, बालकः किं पठति? बालकः पञ्चपाठान् पठति। 1 2 3 4 5 पञ्चपाठान् पठति। बालकः कति पाठान् पठति? बालकः पञ्चपाठान् पठति। बालकः विद्यालये पञ्चपाठान् पठति। बालकः कुत्र पञ्चपाठान् पठति? बालकः विद्यालये पञ्चपाठान् पठति। बालकः किं करोति? बालकः पठति, बालकः किं करोति? पठति। एकमेव पदं, बालकः पठति। बालकः किं पठति? बालकः पञ्चपाठान् पठति। बालकः कति पाठान् पठति? बालकः पञ्चपाठान् पठति। पञ्चपाठान् पठति। बालकः कदा पञ्चपाठान् पठति? बालकः विद्यालये पञ्चपाठान् पठति। कदा? 6 वादने। षड्वादने विद्यालयं गच्छति। नववादने विद्यालये पठति। कदा पठति? नववादने। प्रातःकाले नववादने वा रात्रिसमये? प्रातःकाले नववादने। कुत्र पठति? विद्यालये पठति। बालकः कुत्र नववादने विद्यालये पठति? कुत्र? क्षम्यतां, बालकः नववादने कुत्र पठति? विद्यालये पठति। बालकः नववादने प्रातःकाले विद्यालये कति पाठान् पठति? प्रातःकाले नववादने पञ्चपाठान् पठति। अस्तु, किं कुत्र कदा? पञ्चमपदं कथं? कथं? बालकः पठति, सन्तोषेण पठति वा दुःखेन पठति वा, श्रद्धया पठति वा अश्रद्धया पठति वा इति अस्ति किल, आनन्देन पठति वा कोलाहलेन पठति वा इति प्रश्नः अवगच्छति किल। मम बालकः मम पुत्रः पठति, कथं पठति इति अस्माभिः ज्ञातव्यमस्ति।
कथं कथं पठति बालः सुखम पठति सुखेन पठति सन्तोषेण पठति श्रद्धया पठति आनन्देन श्रद्धया पठति आनन्देन पठति मम मित्रमस्ति कोलाहलेन पठति किल कथं पठति इति तत्र श्रद्धया अश्रद्धया ज्वरमस्ति ज्वरेण अपि पठति बालकः उत्तमबालकः अस्ति ज्वरमस्ति ज्वरेण अपि पठति क्रीडया पठति किल बाल्यकाले बालानां कृते क्रीडया एव पाठयामः उपविशति हस्तमेवं करोतु चेत् न इति गच्छति क्रीडार्थं क्रीडया एव पाठयति माता मातामही क्रीडया शयने शयनसमये पठति शयनसमये पठति शय्यायां पठति शयमानः पठति शयनं कुर्वन् किल अदेव श्रवणं कृत्वा शोकेन शयमानः पठति शयमानः पठति शयमानः शयमानः पठति रोदेन पठति रोदनेन रोदनेन पठति कथम् इति पदस्य अर्थम् अवगतवन्तः इदानीं भवन्तः सर्वे ध्यानं कुर्वन्ति कथं कथं ध्यानं कुर्वन्ति श्रद्धया कुर्वन्ति वा प्रीत्या कुर्वन्ति वा आनन्देन कुर्वन्ति कथं कथं कुर्वन्ति श्रद्धया शान्त्या करोति महोदय उत्तमम् आनन्देन करोति निशब्देन करोति उत्तमम् अत्र कथं पूजां करोति कथं कथं पूजां करोति अय्यो शुक्रवासरः अस्ति इति कुर्मः ईश्वरस्यापि तृप्तिः न भवति ममापि तृप्तिः किल तस्याः सा किमपि डिमाण्ड् न कृतवती मम अद्य शर्करपोङ्गल् एव मम नैवेद्यम् इति मेनु कार्ड् किमपि न कृतवती मम इच्छा अस्ति खादितुम् अतः तत्र यदा यदा समर्पणं कुर्मः यदा भोजनं परिवेषणं कुर्मः यदा कार्यं नैवेद्यं समर्पयामः आत्मसमर्पणेन सह भवेत् अय्यो समयः अभवत् मम भविष्यति तत्र सर्वं सा न शृणोति देवी न शृणोति देवः अपि न शृणोति अतः श्रद्धया कार्यं भक्त्या सावधानेन समर्पणेन एवं कथं कथं कुर्मः एकैकं कार्यम् अहं भोजनं खादामि समयम् अभवत् एवमेवं स्थापयामः गच्छति मुखे तद् अन्तपर्यन्तं न गच्छति एतदपि अस्ति अतः श्रद्धया प्रत्येककार्यमपि श्रद्धया लावण्यतया कुर्मः चेत् बहु लाभः भवति तस्य प्रयोजनं बहु सम्यक् तस्य पूर्णत्वं भवति वा न वा मम शक्त्यानुसारं मम कार्यं मम सत्यानुसारं मम कृतवान् इति अस्माकम् आत्मतृप्तिः आगच्छति अनन्तरं कालक्रमेण सन्तृप्तिः अपि तथा अस्तु कथं कथं योगं करोति श्रद्धया करोति इति अस्ति इदानीं बालकः एव किल बालकः किं करोति बालकः किं पठति कति पाठान् पठति कुत्र पञ्चपाठान् पठति विद्यालये पठति कदा पठति बालकः कथं प्रातःकाले 9:00 विद्यालये पञ्चपाठान् पठति आनन्देन प्रातःकाले 9:00 विद्यालये पञ्चपाठान् पठति अत्र एकं क्रमं स्थापयामः प्रश्नः एव अत्र अस्ति भवन्तः पदानि परिवर्तयितुं शक्यते अभ्याससमये मात्रम् एकं नियमम् एकपदानन्तरम् एकपदम् इति चिन्तयति माता खादति माता किं करोति माता खादति किं खादति भोजनं कति कष्टं किल फलं खादति माता फलं खादति माता किं फलं खादति किं फलं आम्रफलं खादति